मध्य संपूर्णान संस्कृत विश्वविद्यालये कबड्डी प्रतियोगिता आरभ्यते। अस्माकं क्षेत्रं सज्जमस्ति, छात्राश्च सज्जाः वर्तन्ते। तत्र आचार्यवर्येण निर्णयः क्रियते का समूहः प्रथमं प्रहारं करिष्यति। चीटिकावादनेन पुनश्च अस्याः क्रीडायाः समारम्भो सञ्जातः। दुर्गाप्रसादः सम्यक् रूपेण क्रीडां प्रदर्शयति, अतीव उत्साहः विद्यते। सम्यक् रूपेण अयं क्रीडकः क्रीडां शोभनम् अतीव शोभनम् पीठ समूहेन गतः यः क्रीडकः अस्ति सम्यक् रूपेण क्रीडां क्रीडितवान्। श्री आनन्दप्रदः अयम् अवसरः यदा अस्मिन् अवसरे सर्वेपि क्रीडकाः सम्यक् रूपेण क्रीडां प्रदर्शयन्ति सम्यक् रूपेण ते क्रीडां प्रदर्शयन्ति मन्ये सः कोऽपि क्रीडकः निरस्तीकृतः। इमां क्रीडां दृष्ट्वैव मे चेतः मोदते सम्यक् रूपेण ते घर्षणं कुर्वन्ति। पुनश्च एकेन क्रीडकेन पुनः स्वकीयः प्रयासः अनुष्ठितः अस्ति, पश्यामः किं करिष्यति। सम्यक् रूपेण पुनश्च सम्यक् रूपेण गृहीतः क्रीडकः क्रीडकेषु मध्ये द्वन्द्वः भवति, परञ्च सम्यक् रूपेण क्रीडकैः अयं क्रीडकः गृहीतः। चंद्रमौली वेदविधा इयं क्रीडा अतीव आनन्दप्रदा क्रीडकानां कृते विद्यते। तत्र निर्णायकाः सम्यक् रूपेण सन्नद्धाः सन्ति। वयं क्रीडकः सम्यक् रूपेण क्रीडकैः गृहीतः अङ्के उत्थाय क्रीडां गृहीतवन्तः। पुनश्च विद्याविहित वेदविद्यानिधिसमूहः यः समागतः अस्ति तथा यः क्रीडकः आगतः सम्यक् रूपेण क्रीडकैः गृहीतः अस्ति। मन्ये परस्परं तथापि अनेन क्रीडकेन स्वकीयं प्रथमचक्रम् इदानीं समाप्तम्। सर्वेपि सकृत् क्रीडितवन्तः। एतादृशी या क्रीडा अस्ति सा क्रीडा अतीव प्राचीना क्रीडा अस्ति। अस्यां क्रीडायां बलस्यापि बुद्धेरपि आवश्यकता भवति। सम्यक् रूपेण क्रीडकैः अयं क्रीडकः गृहीतः। सम्पूर्णानन्दसंस्कृतविश्वविद्यालय समूहतः यः क्रीडकः क्रीडति सः स्वकीयं प्रयासं कृतवान्, परञ्च सम्यक् रूपेण पुनः अयं लघुबालकः सम्यक् रूपेण क्रीडां कर्तुं समागतः। स्वकीयां बलं प्रदर्शयति, अवशिष्टौ स्तः सम्यक् रूपेण क्रीडां करोति अयं क्रीडकः। तथापि सम्यक् रूपेण क्रीडां क्रीडितवान्, सम्यक् रूपेण गृहीतोपि अङ्कम् अर्जितवान्, प्रथमं स्थानं प्राप्स्यति, तस्य कृते पुरस्कारः निर्धारितः अस्ति। अयं क्रीडकः क्रीडकैः सम्यक् रूपेण गृहीतः। उत्साह सम्पन्नेषु क्रीडकेषु एता विधां क्रीडां या क्रीड्यते तत्र महदानन्दस्य विषयः, तयोर्मध्ये सम्यक् रूपेण क्रीडां करोति अयं विश्वेश्वरवेदभवनतः गतः क्रीडकः। क्रीडकः सम्यक् रूपेण गृहीतः। पुनश्च कबड्डी प्रतियोगिता अत्र आयोजिता, महान् खेलः अयम् आसीत्। अत्र सर्वेपि भागं गृहीतवन्तः। षण्णां संस्थानाम् इयं क्रीडा आसीत्, षड्भिः संस्थाभिः सम्यक् भागः गृहीतः। संस्कृतभाषया भारतीयखेलानां समुत्थानं भवतु। तत्र अस्माकं भारतीयज्ञानपरम्पराकेन्द्रं सम्पूर्णसंस्कृतविश्वविद्यालयः इतोपि भारतीयखेलानाम् अग्रेपि आयोजनं कुर्यात् इति अस्माकं प्रतीक्षा वर्तते।